महामृत्युञ्जयकवचं श्रीगणेशाय नमः। भैरव उवाच शृणुष्व परमेशानि कवचं मन्मुखोदितं। महामृत्युञ्जयस्यास्य न देयं परमाद्भुतं। यं धृत्वा यं पठित्वा च श्रुत्वा च कवचोत्तमं। त्रैलोक्याधिपतिर्भूत्वा सुखितोऽस्मि महेश्वरी। तदेव वर्णयिष्यामि तव प्रीत्या वरानने। तथापि परमं तत्त्वं न दातव्यं दुरात्मने। विनियोगः अस्य श्रीमहामृत्युञ्जयकवचस्य श्रीभैरवऋषिः। गायत्री छन्दः। श्रीमहामृत्युञ्जयो महारुद्रो देवता। ॐ बीजं जूं शक्तिः शः कीलकं हौमिति तत्त्वं। चतुर्वर्गसाधने मृत्युञ्जयकवचपाठे विनियोगः। ॐ चन्द्रमण्डलमध्यस्थं रुद्रं भाले विचिन्त्यतं। तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्तोऽपि जीवति। ॐ जूं सः हौं शिरः पातु देवो मृत्युञ्जयो मम। ॐ श्रीं शिवो ललाटं मे। ॐ हौं भ्रुवौ सदाशिवः। नीलकण्ठो वतान्नेत्रे कपर्दी मे वताच्छ्रुति। त्रिलोचनो वताद्गण्डौ नासां मे त्रिपुरान्तकः। मुखं पीयूषघटभृदोष्ठौ मे कृत्तिकाम्बरः। हनुं मे हाटकेशानो मुखं वटुकभैरवः। कन्धरां कालमथनो गलं गणप्रियोऽवतु। स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु। नखान् मे गिरिजानाथः पायादङ्गुलिसंयुतान्। स्तनौ तारापतिः पातु वक्षः पशुपतिर्मम। कुक्षिं कुबेरवरदः पार्श्वौ मे मारशासनः। शर्वः पातु तथा नाभिं शूलीपृष्ठं ममावतु। शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः। कटिं कालान्तकः पायादूरु मेन्धकघातकः। जागरूको वताज्जानुजङ्घे मे कालभैरवः। गुल्फोपायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु। पादादिमूर्धपर्यन्तमघोरः पातु मे सदा। शिरसः पादपर्यन्तं सद्यो जातो ममावतु। रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः। पूर्वे बलविकर्णो दक्षिणे कालशासनः। पश्चिमे पार्वतीनाथो ह्युत्तरे मां मनोन्मनः। ऐशान्यामीश्वरः पायादाग्नेयामग्निलोचनः। नैऋत्यां शम्भुरव्यान्मां वायव्यां वायुवाहनः। ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः। दशदिक्षु सदा पातु महामृत्युञ्जयश्च मां। रणे राजकुले द्यूते विषमे प्राणसंशये। पायाद् ॐ जूं महारुद्रो देवदेवो दशाक्षरः। प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु। सायं सर्वेश्वरः पातु निशायां नित्यचेतनः। अर्धरात्रे महादेवो निशान्ते मां महोमयः। सर्वदा सर्वतः पातु ॐ जूं सः हौं मृत्युञ्जयः। इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं। फलश्रुति सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं। पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदैवतं। य इदं च पठेन्मन्त्री कवचं वार्चयेत् ततः। तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः। रणे धृत्वा चरेद्युद्धं हत्वा शत्रूञ्जयं लभेत्।
जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखी पुनः। महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात् सर्वतत्प्रशमं याति मृत्युञ्जयप्रसादतः। धनं पुत्रान् सुखं लक्ष्मीमारोग्यं सर्वसम्पदः प्राप्नोति साधकः सद्यो देवि सत्यं न संशयः। इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं स्वयोनिवत्। श्रीरुद्रयामले तन्त्रे श्रीदेवी रहस्ये मृत्युञ्जयकवचं सम्पूर्णम्। व्यासमहर्षि प्रोक्तं रुद्रस्तोत्रम्। व्यास उवाच नमो रुद्राय महते देवदेवाय शूलिने त्र्यम्बकाय त्रिनेत्राय योगिनां गुरवे नमः। नमोऽस्तु वामदेवाय महादेवाय वेधसे शम्भवे स्थाणवे नित्यं शिवाय परमेष्ठिने। नमः सोमाय रुद्राय महाग्रासाय हेतवे प्रपद्येऽहं विरूपाक्षं शरण्यं ब्रह्मचारिणं महादेवं महायोगमीशानं चाम्बिकापतिं योगिनां योगदातारं योगमायासमावृतं योगिनां गुरुमाचार्यं योगिगम्यं पिनाकिनं संसारतारणं रुद्रं ब्रह्माणं ब्रह्मणोऽधिपम् शाश्वतं सर्वगं शान्तं ब्रह्मण्यं ब्राह्मणप्रियं कपर्दिनं कालमूर्तिममूर्तिं परमेश्वरम् एकमूर्तिं महामूर्तिं वेदवेद्यं दिवस्पतिं नीलकण्ठं विश्वमूर्तिं व्यापिनं विश्वरेतसं कालाग्निं कालदहनं कामदं कामनाशनं नमस्ये गिरिशं देवं चन्द्रावयवभूषणं विलोहितं लेलिहानामादित्यं परमेष्ठिनम् उग्रं पशुपतिं भीमं भास्करं परमं तपः। कूर्मपुराणे व्यासमहर्षि प्रोक्तं शिवस्तोत्रं सम्पूर्णम्। श्रीशिवमङ्गलस्तोत्रम्। मङ्गलं भगवान् शम्भुर्मङ्गलं पुरशासनः मङ्गलं सोमसूर्याग्निलोचनो मम मङ्गलं यन्मङ्गलं कुमारस्य गिरिजा कल्पयत्पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलं मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गलं गिरीन्द्रस्य च मेनायास्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलं त्रिपुरं हन्तु कामस्य दिधक्षोरन्धकासुरं भवान्या यत्कृतं भर्तुस्तन्मे भवतु मङ्गलम् ईशुराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम् हारभूषणकेयूरलीलाभुजगभूषयोः शिवयोः सदृशोद्वाहे तन्मे भवतु मङ्गलम् यः शिवो नामरूपाभ्यां या देवी सर्वमङ्गला तयोः संसरणात् पुंसां सर्वतो जयमङ्गलम्। श्रीशिवमङ्गलस्तोत्रं सम्पूर्णम्। महामृत्युञ्जयकवचं श्रीगणेशाय नमः। भैरव उवाच शृणुष्व परमेशानि कवचं मन्मुखोदितं महामृत्युञ्जयस्यास्य न देयं परमाद्भुतम् यं धृत्वा यं पठित्वा च श्रुत्वा च कवचोत्तमं त्रैलोक्याधिपतिर्भूत्वा सुखितोऽस्मि महेश्वरी तदेव वर्णयिष्यामि तव प्रीत्या वरानने तथापि परमं तत्त्वं न दातव्यं दुरात्मने
विनियोगः अस्य श्रीमहामृत्युञ्जयकवचस्य श्रीभैरवऋषिः गायत्री छन्दः श्रीमहामृत्युञ्जयो महारुद्रो देवता ॐ बीजं जूं शक्तिः शः कीलकं हौमिति तत्त्वं चतुर्वर्गसाधने मृत्युञ्जयकवचपाठे विनियोगः। ॐ चन्द्रमण्डलमध्यस्थं रुद्रं भाले विचिन्त्यतं तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्तोऽपि जीवति। ॐ जूं सः हौं शिरः पातु देवो मृत्युञ्जयो मम। ॐ श्रीं शिवो ललाटं मे ॐ हौं भ्रुवौ सदाशिवः। नीलकण्ठोऽवतान्नेत्रे कपर्दी मेऽवताच्छ्रुति त्रिलोचनोऽवताद्गण्डौ नासां मे त्रिपुरान्तकः। मुखं पीयूषघटभृदोष्ठौ मे कृत्तिकाम्बरः हनुं मे हाटकेशानो मुखं वटुकभैरवः। कन्धरां कालमथनो गलं गणप्रियोऽवतु स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु। नखान् मे गिरिजानाथः पायादङ्गुलिसंयुतान् स्तनौ तारापतिः पातु वक्षः पशुपतिर्मम। कुक्षिं कुबेरवरदः पार्श्वौ मे मारशासनः शर्वः पातु तथा नाभिं शूलीपृष्ठं ममावतु। शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिं कालान्तकः पायादूरु मेन्धकघातकः। जागरूकोऽवताज्जानुजङ्घे मे कालभैरवः गुल्फोपायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु। पादादिमूर्धपर्यन्तमघोरः पातु मे सदा शिरसः पादपर्यन्तं सद्यो जातो ममावतु। रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः पूर्वे बलविकर्णो दक्षिणे कालशासनः पश्चिमे पार्वतीनाथो ह्युत्तरे मां मनोन्मनः। ऐशान्यामीश्वरः पायादाग्नेयामग्निलोचनः नैऋत्यां शम्भुरव्यान्मां वायव्यां वायुवाहनः ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः। दशदिक्षु सदा पातु महामृत्युञ्जयश्च मां रणे राजकुले द्यूते विषमे प्राणसंशये। पायाद् ॐ जूं महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु। सायं सर्वेश्वरः पातु निशायां नित्यचेतनः अर्धरात्रे महादेवो निशान्ते मां महोमयः। सर्वदा सर्वतः पातु ॐ जूं सः हौं मृत्युञ्जयः। इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं फलश्रुति सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदैवतं। य इदं च पठेन्मन्त्री कवचं वार्चयेत् ततः तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः। रणे धृत्वा चरेद्युद्धं हत्वा शत्रूञ्जयं लभेत् जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखी पुनः। महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात् सर्वतत्प्रशमं याति मृत्युञ्जयप्रसादतः। धनं पुत्रान् सुखं लक्ष्मीमारोग्यं सर्वसम्पदः प्राप्नोति साधकः सद्यो देवि सत्यं न संशयः। इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु
गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं स्वयोनिवत्। श्रीरुद्रयामले तन्त्रे श्रीदेवी रहस्ये मृत्युञ्जयकवचं सम्पूर्णम्। व्यासमहर्षि प्रोक्तं रुद्रस्तोत्रम्। व्यास उवाच नमो रुद्राय महते देवदेवाय शूलिने त्र्यम्बकाय त्रिनेत्राय योगिनां गुरवे नमः। नमोऽस्तु वामदेवाय महादेवाय वेधसे शम्भवे स्थाणवे नित्यं शिवाय परमेष्ठिने। नमः सोमाय रुद्राय महाग्रासाय हेतवे प्रपद्येऽहं विरूपाक्षं शरण्यं ब्रह्मचारिणं महादेवं महायोगमीशानं चाम्बिकापतिं योगिनां योगदातारं योगमायासमावृतं योगिनां गुरुमाचार्यं योगिगम्यं पिनाकिनं संसारतारणं रुद्रं ब्रह्माणं ब्रह्मणोऽधिपं शाश्वतं सर्वगं शान्तं ब्रह्मण्यं ब्राह्मणप्रियं कपर्दिनं कालमूर्तिममूर्तिं परमेश्वरम् एकमूर्तिं महामूर्तिं वेदवेद्यं दिवस्पतिं नीलकण्ठं विश्वमूर्तिं व्यापिनं विश्वरेतसं कालाग्निं कालदहनं कामदं कामनाशनं नमस्ये गिरिशं देवं चन्द्रावयवभूषणं विलोहितं लेलिहानामादित्यं परमेष्ठिनम् उग्रं पशुपतिं भीमं भास्करं परमं तपः। कूर्मपुराणे व्यासमहर्षि प्रोक्तं शिवस्तोत्रं सम्पूर्णम्। श्रीशिवमङ्गलस्तोत्रम्। मङ्गलं भगवान् शम्भुर्मङ्गलं पुरशासनः मङ्गलं सोमसूर्याग्निलोचनो मम मङ्गलम् यन्मङ्गलं कुमारस्य गिरिजा कल्पयत्पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलम्। मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गलं गिरीन्द्रस्य च मेनायास्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम्। त्रिपुरं हन्तु कामस्य दिधक्षोरन्धकासुरं भवान्या यत्कृतं भर्तुस्तन्मे भवतु मङ्गलम्। ईशुराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम्। हारभूषणकेयूरलीलाभुजगभूषयोः शिवयोः सदृशोद्वाहे तन्मे भवतु मङ्गलम्। यः शिवो नामरूपाभ्यां या देवी सर्वमङ्गला तयोः संसरणात् पुंसां सर्वतो जयमङ्गलम्। श्रीशिवमङ्गलस्तोत्रं सम्पूर्णम्। महामृत्युञ्जयकवचं श्रीगणेशाय नमः। भैरव उवाच शृणुष्व परमेशानि कवचं मन्मुखोदितं महामृत्युञ्जयस्यास्य न देयं परमाद्भुतं यं धृत्वा यं पठित्वा च श्रुत्वा च कवचोत्तमं त्रैलोक्याधिपतिर्भूत्वा सुखितोऽस्मि महेश्वरी तदेव वर्णयिष्यामि तव प्रीत्या वरानने तथापि परमं तत्त्वं न दातव्यं दुरात्मने। विनियोगः अस्य श्रीमहामृत्युञ्जयकवचस्य श्रीभैरवऋषिः गायत्री छन्दः श्रीमहामृत्युञ्जयो महारुद्रो देवता ॐ बीजं जूं शक्तिः शः कीलकं हौमिति तत्त्वं चतुर्वर्गसाधने मृत्युञ्जयकवचपाठे विनियोगः। ॐ चन्द्रमण्डलमध्यस्थं रुद्रं भाले विचिन्त्यतं
तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्तोऽपि जीवति। ॐ जूं सः हौं शिरः पातु देवो मृत्युञ्जयो मम। ॐ श्रीं शिवो ललाटं मे। ॐ हौं भ्रुवौ सदाशिवः। नीलकण्ठो वतान्नेत्रे कपर्दी मे वताच्छ्रुति। त्रिलोचनो वताद्गण्डौ नासां मे त्रिपुरान्तकः। मुखं पीयूषघटभृदोष्ठौ मे कृत्तिकाम्बरः। हनुं मे हाटकेशानो मुखं वटुकभैरवः। कन्धरां कालमथनो गलं गणप्रियोऽवतु। स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु। नखान्मे गिरिजानाथः पायादङ्गुलिसंयुतान्। स्तनौ तारापतिः पातु वक्षः पशुपतिर्मम। कुक्षिं कुबेरवरदः पार्श्वौ मे मारशासनः। शर्वः पातु तथा नाभिं शूलीपृष्ठं ममावतु। शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः। कटिं कालान्तकः पायादूरु मेन्धकघातकः। जागरूको वताज्जानुजङ्घे मे कालभैरवः। गुल्फोपायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु। पादादिमूर्धपर्यन्तमघोरः पातु मे सदा। शिरसः पादपर्यन्तं सद्यो जातो ममावतु। रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः। पूर्वे बलविकर्णो दक्षिणे कालशासनः। पश्चिमे पार्वतीनाथो ह्युत्तरे मां मनोन्मनः। ऐशान्यामीश्वरः पायादाग्नेयामग्निलोचनः। नैऋत्यां शम्भुरव्यान्मां वायव्यां वायुवाहनः। ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः। दशदिक्षु सदा पातु महामृत्युञ्जयश्च मां। रणे राजकुले द्यूते विषमे प्राणसंशये। पायाद् ॐ जूं महारुद्रो देवदेवो दशाक्षरः। प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु। सायं सर्वेश्वरः पातु निशायां नित्यचेतनः। अर्धरात्रे महादेवो निशान्ते मां महोमयः। सर्वदा सर्वतः पातु ॐ जूं सः हौं मृत्युञ्जयः। इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभम्। फलश्रुति सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं। पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदैवतं। य इदं च पठेन्मन्त्री कवचं वार्चयेत् ततः। तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः। रणे धृत्वा चरेद्युद्धं हत्वा शत्रूञ्जयं लभेत्। जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखी पुनः। महाभये महारोगे महामारी भये तथा। दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात्। सर्वतत्प्रशमं याति मृत्युञ्जयप्रसादतः। धनं पुत्रान् सुखं लक्ष्मीमारोग्यं सर्वसम्पदः। प्राप्नोति साधकः सद्यो देवि सत्यं न संशयः। इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु। गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं स्वयोनिवत्। श्रीरुद्रयामले तन्त्रे श्रीदेवी रहस्ये मृत्युञ्जयकवचं सम्पूर्णम्। व्यासमहर्षि प्रोक्तं रुद्रस्तोत्रम्। व्यास उवाच नमो रुद्राय महते देवदेवाय शूलिने। त्र्यम्बकाय त्रिनेत्राय योगिनां गुरवे नमः। नमोऽस्तु वामदेवाय महादेवाय वेधसे।
शम्भवे स्थाणवे नित्यं शिवाय परमेष्ठिने। नमः सोमाय रुद्राय महाग्रासाय हेतवे। प्रपद्येऽहं विरूपाक्षं शरण्यं ब्रह्मचारिणं। महादेवं महायोगमीशानं चाम्बिकापतिं। योगिनां योगदातारं योगमायासमावृतं। योगिनां गुरुमाचार्यं योगिगम्यं पिनाकिनं। संसारतारणं रुद्रं ब्रह्माणं ब्रह्मणोऽधिपं। शाश्वतं सर्वगं शान्तं ब्रह्मण्यं ब्राह्मणप्रियं। कपर्दिनं कालमूर्तिममूर्तिं परमेश्वरम्। एकमूर्तिं महामूर्तिं वेदवेद्यं दिवस्पतिं। नीलकण्ठं विश्वमूर्तिं व्यापिनं विश्वरेतसं। कालाग्निं कालदहनं कामदं कामनाशनं। नमस्ये गिरिशं देवं चन्द्रावयवभूषणं। विलोहितं लेलिहानामादित्यं परमेष्ठिनम्। उग्रं पशुपतिं भीमं भास्करं परमं तपः। कूर्मपुराणे व्यासमहर्षिप्रोक्तं शिवस्तोत्रं सम्पूर्णम्। श्रीशिवमङ्गलस्तोत्रम्। मङ्गलं भगवान् शम्भुर्मङ्गलं पुरशासनः। मङ्गलं सोमसूर्याग्निलोचनो मम मङ्गलम्। यन्मङ्गलं कुमारस्य गिरिजा कल्पयत्पुरा। तारकं जेतुकामस्य तन्मे भवतु मङ्गलम्। मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः। मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गलम्। गिरीन्द्रस्य च मेनायास्त्रैलोक्यस्य तपः फले। पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम्। त्रिपुरं हन्तु कामस्य दिधक्षोरन्धकासुरं। भवान्या यत्कृतं भर्तुस्तन्मे भवतु मङ्गलम्। ईशुराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम्। हारभूषणकेयूरलीलाभुजगभूषयोः शिवयोः सदृशोद्वाहे तन्मे भवतु मङ्गलम्। यः शिवो नामरूपाभ्यां या देवी सर्वमङ्गला तयोः संसरणात् पुंसां सर्वतो जयमङ्गलम्। श्रीशिवमङ्गलस्तोत्रं सम्पूर्णम्। महामृत्युञ्जयकवचं श्रीगणेशाय नमः। भैरव उवाच शृणुष्व परमेशानि कवचं मन्मुखोदितं। महामृत्युञ्जयस्यास्य न देयं परमाद्भुतं। यं धृत्वा यं पठित्वा च श्रुत्वा च कवचोत्तमं। त्रैलोक्याधिपतिर्भूत्वा सुखितोऽस्मि महेश्वरी। तदेव वर्णयिष्यामि तव प्रीत्या वरानने। तथापि परमं तत्त्वं न दातव्यं दुरात्मने। विनियोगः अस्य श्रीमहामृत्युञ्जयकवचस्य श्रीभैरवऋषिः। गायत्री छन्दः। श्रीमहामृत्युञ्जयो महारुद्रो देवता। ॐ बीजं जूं शक्तिः शः कीलकं हौमिति तत्त्वं। चतुर्वर्गसाधने मृत्युञ्जयकवचपाठे विनियोगः। ॐ चन्द्रमण्डलमध्यस्थं रुद्रं भाले विचिन्त्यतं। तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्तोऽपि जीवति। ॐ जूं सः हौं शिरः पातु देवो मृत्युञ्जयो मम। ॐ श्रीं शिवो ललाटं मे। ॐ हौं भ्रुवौ सदाशिवः। नीलकण्ठोऽवतान्नेत्रे कपर्दिमेवताच्छ्रुति। त्रिलोचनोऽवताद्गण्डौ नासां मे त्रिपुरान्तकः। मुखं पीयूषघटभृदोष्ठौ मे कृत्तिकाम्बरः।
हनुं मे हाटकेशानो मुखं वटुकभैरवः कन्धरां कालमथनो गलं गणप्रियोऽवतु स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु नखान्मे गिरिजानाथः पायादङ्गुलिसंयुतान् स्तनौ तारापतिः पातु वक्षः पशुपतिर्मम कुक्षिं कुबेरवरदः पार्श्वौ मे मारशासनः शर्वः पातु तथा नाभिं शूलीपृष्ठं ममावतु शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिं कालान्तकः पायादूरु मेन्धकघातकः जागरूकोऽवताज्जानुजङ्घे मे कालभैरवः गुल्फोपायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु पादादिमूर्धपर्यन्तमघोरः पातु मे सदा शिरसः पादपर्यन्तं सद्यो जातो ममावतु रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः पूर्वे बलविकर्णो दक्षिणे कालशासनः पश्चिमे पार्वतीनाथो ह्युत्तरे मां मनोन्मनः ऐशान्यामीश्वरः पायादाग्नेयामग्निलोचनः नैऋत्यां शम्भुरव्यान्मां वायव्यां वायुवाहनः ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः दशदिक्षु सदा पातु महामृत्युञ्जयश्च मां रणे राजकुले द्यूते विषमे प्राणसंशये पायाद् ॐ जूं महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु सायं सर्वेश्वरः पातु निशायां नित्यचेतनः अर्धरात्रे महादेवो निशान्ते मां महोमयः सर्वदा सर्वतः पातु ॐ जूं सः हौं मृत्युञ्जयः इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं फलश्रुति सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदैवतं य इदं च पठेन्मन्त्री कवचं वार्चयेत् ततः तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः रणे धृत्वा चरेद्युद्धं हत्वा शत्रूञ्जयं लभेत् जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखी पुनः महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात् सर्वतत्प्रशमं याति मृत्युञ्जयप्रसादतः धनं पुत्रान् सुखं लक्ष्मीमारोग्यं सर्वसम्पदः प्राप्नोति साधकः सद्यो देवि सत्यं न संशयः इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं स्वयोनिवत् श्रीरुद्रयामले तन्त्रे श्रीदेवी रहस्ये मृत्युञ्जयकवचं सम्पूर्णम् व्यासमहर्षि प्रोक्तं रुद्रस्तोत्रं व्यास उवाच नमो रुद्राय महते देवदेवाय शूलिने त्र्यम्बकाय त्रिनेत्राय योगिनां गुरवे नमः नमोऽस्तु वामदेवाय महादेवाय वेधसे शम्भवे स्थाणवे नित्यं शिवाय परमेष्ठिने नमः सोमाय रुद्राय महाग्रासाय हेतवे प्रपद्येऽहं विरूपाक्षं शरण्यं ब्रह्मचारिणं महादेवं महायोगमीशानं चाम्बिकापतिं योगिनां योगदातारं योगमायासमावृतं योगिनां गुरुमाचार्यं योगिगम्यं पिनाकिनं संसारतारणं रुद्रं ब्रह्माणं ब्रह्मणोऽधिपम्
शाश्वतं सर्वगं शान्तं ब्रह्मण्यं ब्राह्मणप्रियं कपर्दिनं कालमूर्तिममूर्तिं परमेश्वरम् एकमूर्तिं महामूर्तिं वेदवेद्यं दिवस्पतिं नीलकण्ठं विश्वमूर्तिं व्यापिनं विश्वरेतसं कालाग्निं कालदहनं कामदं कामनाशनं नमस्ये गिरिशं देवं चन्द्रावयवभूषणं विलोहितं लेलिहानामादित्यं परमेष्ठिनम् उग्रं पशुपतिं भीमं भास्करं परमं तपः। कूर्मपुराणे व्यासमहर्षिप्रोक्तं शिवस्तोत्रं सम्पूर्णम्। श्रीशिवमङ्गलस्तोत्रम्। मङ्गलं भगवान् शम्भुर्मङ्गलं पुरशासनः मङ्गलं सोमसूर्याग्निलोचनो मम मङ्गलम् यन्मङ्गलं कुमारस्य गिरिजा कल्पयत्पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलम् मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गलं गिरीन्द्रस्य च मेनायास्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम् त्रिपुरं हन्तु कामस्य दिधक्षोरन्धकासुरं भवान्या यत्कृतं भर्तुस्तन्मे भवतु मङ्गलम् ईशुराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम् हारभूषणकेयूरलीलाभुजगभूषयोः शिवयोः सदृशोद्वाहे तन्मे भवतु मङ्गलम् यः शिवो नामरूपाभ्यां या देवी सर्वमङ्गला तयोः संसरणात् पुंसां सर्वतो जयमङ्गलम्। श्रीशिवमङ्गलस्तोत्रं सम्पूर्णम्। महामृत्युञ्जयकवचं श्रीगणेशाय नमः। भैरव उवाच शृणुष्व परमेशानि कवचं मन्मुखोदितं महामृत्युञ्जयस्यास्य न देयं परमाद्भुतं यं धृत्वा यं पठित्वा च श्रुत्वा च कवचोत्तमं त्रैलोक्याधिपतिर्भूत्वा सुखितोऽस्मि महेश्वरी तदेव वर्णयिष्यामि तव प्रीत्या वरानने तथापि परमं तत्त्वं न दातव्यं दुरात्मने। विनियोगः अस्य श्रीमहामृत्युञ्जयकवचस्य श्रीभैरवऋषिः गायत्री छन्दः श्रीमहामृत्युञ्जयो महारुद्रो देवता ॐ बीजं जूं शक्तिः शः कीलकं हौमिति तत्त्वं चतुर्वर्गसाधने मृत्युञ्जयकवचपाठे विनियोगः। ॐ चन्द्रमण्डलमध्यस्थं रुद्रं भाले विचिन्त्यतं तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्तोऽपि जीवति। ॐ जूं सः हौं शिरः पातु देवो मृत्युञ्जयो मम। ॐ श्रीं शिवो ललाटं मे ॐ हौं भ्रुवौ सदाशिवः नीलकण्ठो वतान्नेत्रे कपर्दिमेवताच्छ्रुति त्रिलोचनो वताद्गण्डौ नासां मे त्रिपुरान्तकः मुखं पीयूषघटभृदोष्ठौ मे कृत्तिकाम्बरः हनुं मे हाटकेशानो मुखं वटुकभैरवः कन्धरां कालमथनो गलं गणप्रियोऽवतु स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु नखान् मे गिरिजानाथः पायादङ्गुलिसंयुतान् स्तनौ तारापतिः पातु वक्षः पशुपतिर्मम कुक्षिं कुबेरवरदः पार्श्वौ मे मारशासनः शर्वः पातु तथा नाभिं शूलीपृष्ठं ममावतु
शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिं कालान्तकः पायादूरु मेन्धकघातकः जागरूकोऽवताज्जानुजङ्घे मे कालभैरवः गुल्फोपायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु पादादिमूर्धपर्यन्तमघोरः पातु मे सदा शिरसः पादपर्यन्तं सद्यो जातो ममावतु रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः पूर्वे बलविकर्णो दक्षिणे कालशासनः पश्चिमे पार्वतीनाथो ह्युत्तरे मां मनोन्मनः ऐशान्यामीश्वरः पायादाग्नेयामग्निलोचनः नैऋत्यां शम्भुरव्यान्मां वायव्यां वायुवाहनः ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः दशदिक्षु सदा पातु महामृत्युञ्जयश्च मां रणे राजकुले द्यूते विषमे प्राणसंशये पायाद् ॐ जूं महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु सायं सर्वेश्वरः पातु निशायां नित्यचेतनः अर्धरात्रे महादेवो निशान्ते मां महोमयः सर्वदा सर्वतः पातु ॐ जूं सः हौं मृत्युञ्जयः इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं फलश्रुति सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदैवतं य इदं च पठेन्मन्त्री कवचं वार्चयेत् ततः तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः रणे धृत्वा चरेद्युद्धं हत्वा शत्रूञ्जयं लभेत् जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखी पुनः महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात् सर्वतत्प्रशमं याति मृत्युञ्जयप्रसादतः धनं पुत्रान् सुखं लक्ष्मीमारोग्यं सर्वसम्पदः प्राप्नोति साधकः सद्यो देवि सत्यं न संशयः इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं स्वयोनिवत् श्रीरुद्रयामले तन्त्रे श्रीदेवी रहस्ये मृत्युञ्जयकवचं सम्पूर्णम् व्यासमहर्षि प्रोक्तं रुद्रस्तोत्रम् व्यास उवाच नमो रुद्राय महते देवदेवाय शूलिने त्र्यम्बकाय त्रिनेत्राय योगिनां गुरवे नमः नमोऽस्तु वामदेवाय महादेवाय वेधसे शम्भवे स्थाणवे नित्यं शिवाय परमेष्ठिने नमः सोमाय रुद्राय महाग्रासाय हेतवे प्रपद्येऽहं विरूपाक्षं शरण्यं ब्रह्मचारिणं महादेवं महायोगमीशानं चाम्बिकापतिं योगिनां योगदातारं योगमायासमावृतं योगिनां गुरुमाचार्यं योगिगम्यं पिनाकिनं संसारतारणं रुद्रं ब्रह्माणं ब्रह्मणोऽधिपं शाश्वतं सर्वगं शान्तं ब्रह्मण्यं ब्राह्मणप्रियं कपर्दिनं कालमूर्तिममूर्तिं परमेश्वरम् एकमूर्तिं महामूर्तिं वेदवेद्यं दिवस्पतिं नीलकण्ठं विश्वमूर्तिं व्यापिनं विश्वरेतसं कालाग्निं कालदहनं कामदं कामनाशनं नमस्ये गिरिशं देवं चन्द्रावयवभूषणं विलोहितं लेलिहानामादित्यं परमेष्ठिनं
उग्रं पशुपतिं भीमं भास्करं परमं तपः। कूर्मपुराणे व्यासमहर्षिप्रोक्तं शिवस्तोत्रं सम्पूर्णम्। श्रीशिवमङ्गलस्तोत्रम्। मङ्गलं भगवान् शम्भुर्मङ्गलं पुरशासनः। मङ्गलं सोमसूर्याग्निलोचनो मम मङ्गलम्। यन्मङ्गलं कुमारस्य गिरिजा कल्पयत्पुरा। तारकं जेतुकामस्य तन्मे भवतु मङ्गलम्। मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः। मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गलम्। गिरीन्द्रस्य च मेनायास्त्रैलोक्यस्य तपः फले। पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम्। त्रिपुरं हन्तु कामस्य दिधक्षोरन्धकासुरम्। भवान्या यत्कृतं भर्तुस्तन्मे भवतु मङ्गलम्। ईशुराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम्। हारभूषणकेयूरलीलाभुजगभूषयोः शिवयोः सदृशोद्बाहे तन्मे भवतु मङ्गलम्। यः शिवो नामरूपाभ्यां या देवी सर्वमङ्गला तयोः संसरणात् पुंसां सर्वतो जयमङ्गलम्। श्रीशिवमङ्गलस्तोत्रं सम्पूर्णम्। महामृत्युञ्जयकवचं श्रीगणेशाय नमः। भैरव उवाच शृणुष्व परमेशानि कवचं मन्मुखोदितं। महामृत्युञ्जयस्यास्य न देयं परमाद्भुतं। यं धृत्वा यं पठित्वा च श्रुत्वा च कवचोत्तमं। त्रैलोक्याधिपतिर्भूत्वा सुखितोऽस्मि महेश्वरी। तदेव वर्णयिष्यामि तव प्रीत्या वरानने। तथापि परमं तत्त्वं न दातव्यं दुरात्मने। विनियोगः अस्य श्रीमहामृत्युञ्जयकवचस्य श्रीभैरवऋषिः गायत्री छन्दः। श्रीमहामृत्युञ्जयो महारुद्रो देवता। ॐ बीजं जूं शक्तिः शः कीलकं हौमिति तत्त्वं चतुर्वर्गसाधने मृत्युञ्जयकवचपाठे विनियोगः। ॐ चन्द्रमण्डलमध्यस्थं रुद्रं भाले विचिन्त्यतं। तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्तोऽपि जीवति। ॐ जूं सः हौं शिरः पातु देवो मृत्युञ्जयो मम। ॐ श्रीं शिवो ललाटं मे। ॐ हौं भ्रुवौ सदाशिवः। नीलकण्ठो वतान्नेत्रे कपर्दी मे वताच्छ्रुति। त्रिलोचनो वताद्गण्डौ नासां मे त्रिपुरान्तकः। मुखं पीयूषघटभृदोष्ठौ मे कृत्तिकाम्बरः। हनुं मे हाटकेशानो मुखं वटुकभैरवः। कन्धरां कालमथनो गलं गणप्रियोऽवतु। स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु। नखान्मे गिरिजानाथः पायादङ्गुलिसंयुतान्। स्तनौ तारापतिः पातु वक्षः पशुपतिर्मम। कुक्षिं कुबेरवरदः पार्श्वौ मे मारशासनः। शर्वः पातु तथा नाभिं शूलीपृष्ठं ममावतु। शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः। कटिं कालान्तकः पायादूरु मेन्धकघातकः। जागरूको वताज्जानुजङ्घे मे कालभैरवः। गुल्फोपायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु। पादादिमूर्धपर्यन्तमघोरः पातु मे सदा। शिरसः पादपर्यन्तं सद्यो जातो ममावतु। रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः।
पूर्वे बलविकर्णो दक्षिणे कालशासनः पश्चिमे पार्वतीनाथो ह्युत्तरे मां मनोन्मनः ऐशान्यामीश्वरः पायादाग्नेयामग्निलोचनः नैऋत्यां शम्भुरव्यान्मां वायव्यां वायुवाहनः ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः दशदिक्षु सदा पातु महामृत्युञ्जयश्च मां रणे राजकुले द्यूते विषमे प्राणसंशये पायाद् ॐ जूं महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु सायं सर्वेश्वरः पातु निशायां नित्यचेतनः अर्धरात्रे महादेवो निशान्ते मां महोमयः सर्वदा सर्वतः पातु ॐ जूं सः हौं मृत्युञ्जयः इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभम् फलश्रुति सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदैवतं य इदं च पठेन्मन्त्री कवचं वार्चयेत् ततः तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः रणे धृत्वा चरेद्युद्धं हत्वा शत्रूञ्जयं लभेत् जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखी पुनः महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात् सर्वतत्प्रशमं याति मृत्युञ्जयप्रसादतः धनं पुत्रान् सुखं लक्ष्मीमारोग्यं सर्वसम्पदः प्राप्नोति साधकः सद्यो देवि सत्यं न संशयः इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं स्वयोनिवत् श्रीरुद्रयामले तन्त्रे श्रीदेवी रहस्ये मृत्युञ्जयकवचं सम्पूर्णम् व्यासमहर्षि प्रोक्तं रुद्रस्तोत्रम् व्यास उवाच नमो रुद्राय महते देवदेवाय शूलिने त्र्यम्बकाय त्रिनेत्राय योगिनां गुरवे नमः नमोऽस्तु वामदेवाय महादेवाय वेधसे शम्भवे स्थाणवे नित्यं शिवाय परमेष्ठिने नमः सोमाय रुद्राय महाग्रासाय हेतवे प्रपद्येऽहं विरूपाक्षं शरण्यं ब्रह्मचारिणं महादेवं महायोगमीशानं चाम्बिकापतिं योगिनां योगदातारं योगमायासमावृतं योगिनां गुरुमाचार्यं योगिगम्यं पिनाकिनं संसारतारणं रुद्रं ब्रह्माणं ब्रह्मणोऽधिपम् शाश्वतं सर्वगं शान्तं ब्रह्मण्यं ब्राह्मणप्रियं कपर्दिनं कालमूर्तिममूर्तिं परमेश्वरम् एकमूर्तिं महामूर्तिं वेदवेद्यं दिवस्पतिं नीलकण्ठं विश्वमूर्तिं व्यापिनं विश्वरेतसं कालाग्निं कालदहनं कामदं कामनाशनं नमस्ये गिरिशं देवं चन्द्रावयवभूषणं विलोहितं लेलिहानामादित्यं परमेष्ठिनम् उग्रं पशुपतिं भीमं भास्करं परमं तपः कूर्मपुराणे व्यासमहर्षि प्रोक्तं शिवस्तोत्रं सम्पूर्णम् श्रीशिवमङ्गलस्तोत्रम् मङ्गलं भगवान् शम्भुर्मङ्गलं पुरशासनः मङ्गलं सोमसूर्याग्निलोचनो मम मङ्गलं यन्मङ्गलं कुमारस्य गिरिजा कल्पयत्पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलं
मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गलम् गिरीन्द्रस्य च मेनायास्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम् त्रिपुरं हन्तु कामस्य दिधक्षोरन्धकासुरं भवान्या यत्कृतं भर्तुस्तन्मे भवतु मङ्गलम् ईशुराज्ञानुयातस्य वीरभद्रस्य शूलिना यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम् हारभूषणकेयूरलीलाभुजगभूषयोः शिवयोः सदृशोद्वाहे तन्मे भवतु मङ्गलम् यः शिवो नामरूपाभ्यां या देवी सर्वमङ्गला तयोः संसरणात् पुंसां सर्वतो जयमङ्गलम् श्रीशिवमङ्गलस्तोत्रं सम्पूर्णम् महामृत्युञ्जयकवचं श्रीगणेशाय नमः। भैरव उवाच शृणुष्व परमेशानि कवचं मन्मुखोदितं महामृत्युञ्जयस्यास्य न देयं परमाद्भुतं यं धृत्वा यं पठित्वा च श्रुत्वा च कवचोत्तमं त्रैलोक्याधिपतिर्भूत्वा सुखितोऽस्मि महेश्वरी तदेव वर्णयिष्यामि तव प्रीत्या वरानने तथापि परमं तत्त्वं न दातव्यं दुरात्मने। विनियोगः अस्य श्रीमहामृत्युञ्जयकवचस्य श्रीभैरवऋषिः गायत्री छन्दः श्रीमहामृत्युञ्जयो महारुद्रो देवता ॐ बीजं जूं शक्तिः शः कीलकं हौमिति तत्त्वं चतुर्वर्गसाधने मृत्युञ्जयकवचपाठे विनियोगः। ॐ चन्द्रमण्डलमध्यस्थं रुद्रं भाले विचिन्त्यतं तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्तोऽपि जीवति। ॐ जूं सः हौं शिरः पातु देवो मृत्युञ्जयो मम। ॐ श्रीं शिवो ललाटं मे ॐ हौं भ्रुवौ सदाशिवः नीलकण्ठोऽवतान्नेत्रे कपर्दी मेऽवताच्छ्रुति त्रिलोचनो वताद्गण्डौ नासां मे त्रिपुरान्तकः मुखं पीयूषघटभृदोष्ठौ मे कृत्तिकाम्बरः हनुं मे हाटकेशानो मुखं वटुकभैरवः कन्धरां कालमथनो गलं गणप्रियोऽवतु स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु नखान् मे गिरिजानाथः पायादङ्गुलिसंयुतान् स्तनौ तारापतिः पातु वक्षः पशुपतिर्मम कुक्षिं कुबेरवरदः पार्श्वौ मे मारशासनः शर्वः पातु तथा नाभिं शूलीपृष्ठं ममावतु शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिं कालान्तकः पायादूरु मेन्धकघातकः जागरूकोऽवताज्जानुजङ्घे मे कालभैरवः गुल्फोपायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु पादादिमूर्धपर्यन्तमघोरः पातु मे सदा शिरसः पादपर्यन्तं सद्यो जातो ममावतु रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः पूर्वे बलविकर्णो दक्षिणे कालशासनः पश्चिमे पार्वतीनाथो ह्युत्तरे मां मनोन्मनः ऐशान्यामीश्वरः पायादाग्नेयामग्निलोचनः नैऋत्यां शम्भुरव्यान्मां वायव्यां वायुवाहनः ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः दशदिक्षु सदा पातु महामृत्युञ्जयश्च मां
रणे राजकुले द्यूते विषमे प्राणसंशये पायाद् ॐ जूं महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु सायं सर्वेश्वरः पातु निशायां नित्यचेतनः अर्धरात्रे महादेवो निशान्ते मां महोमयः सर्वदा सर्वतः पातु ॐ जूं सः हौं मृत्युञ्जयः इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं फलश्रुति सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं पुण्यं पुण्यप्रदं दिव्यं देवदेवाधिदैवतं य इदं च पठेन्मन्त्री कवचं वार्चयेत् ततः तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः रणे धृत्वा चरेद्युद्धं हत्वा शत्रूञ्जयं लभेत् जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखी पुनः महाभये महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरात् सर्वतत्प्रशमं याति मृत्युञ्जयप्रसादतः धनं पुत्रान् सुखं लक्ष्मीमारोग्यं सर्वसम्पदः प्राप्नोति साधकः सद्यो देवि सत्यं न संशयः इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं स्वयोनिवत् श्रीरुद्रयामले तन्त्रे श्रीदेवी रहस्ये मृत्युञ्जयकवचं सम्पूर्णम् व्यासमहर्षि प्रोक्तं रुद्रस्तोत्रं व्यास उवाच नमो रुद्राय महते देवदेवाय शूलिने त्र्यम्बकाय त्रिनेत्राय योगिनां गुरवे नमः नमोऽस्तु वामदेवाय महादेवाय वेधसे शम्भवे स्थाणवे नित्यं शिवाय परमेष्ठिने नमः सोमाय रुद्राय महाग्रासाय हेतवे प्रपद्येऽहं विरूपाक्षं शरण्यं ब्रह्मचारिणं महादेवं महायोगमीशानं चाम्बिकापतिं योगिनां योगदातारं योगमायासमावृतं योगिनां गुरुमाचार्यं योगिगम्यं पिनाकिनं संसारतारणं रुद्रं ब्रह्माणं ब्रह्मणोऽधिपं शाश्वतं सर्वगं शान्तं ब्रह्मण्यं ब्राह्मणप्रियं कपर्दिनं कालमूर्तिममूर्तिं परमेश्वरम् एकमूर्तिं महामूर्तिं वेदवेद्यं दिवस्पतिं नीलकण्ठं विश्वमूर्तिं व्यापिनं विश्वरेतसं कालाग्निं कालदहनं कामदं कामनाशनं नमस्ये गिरिशं देवं चन्द्रावयवभूषणं विलोहितं लेलिहानामादित्यं परमेष्ठिनम् उग्रं पशुपतिं भीमं भास्करं परमं तपः कूर्मपुराणे व्यासमहर्षि प्रोक्तं शिवस्तोत्रं सम्पूर्णम् श्रीशिवमङ्गलस्तोत्रं मङ्गलं भगवान् शम्भुर्मङ्गलं पुरशासनः मङ्गलं सोमसूर्याग्निलोचनो मम मङ्गलम् यन्मङ्गलं कुमारस्य गिरिजा कल्पयत्पुरा तारकं जेतुकामस्य तन्मे भवतु मङ्गलम् मङ्गलं पार्वतीनाथो मङ्गलं जाह्नवीधरः मङ्गलं गिरिजादेवी मङ्गलं सर्वमङ्गलं गिरीन्द्रस्य च मेनायास्त्रैलोक्यस्य तपः फले पार्वत्या जन्मदिवसे तन्मे भवतु मङ्गलम् त्रिपुरं हन्तु कामस्य दिधक्षोरन्धकासुरं भवान्या यत्कृतं भर्तुस्तन्मे भवतु मङ्गलम् ईशुराज्ञानुयातस्य वीरभद्रस्य शूलिना
यत्कृतं मङ्गलं कार्यं तन्मे भवतु मङ्गलम्। हारभूषणकेयूरलीलाभुजगभूषयोः शिवयोः सदृशोद्वाहे तन्मे भवतु मङ्गलम्। यः शिवो नामरूपाभ्यां या देवी सर्वमङ्गला तयोः संसरणात् पुंसां सर्वतो जयमङ्गलम्। श्रीशिवमङ्गलस्तोत्रं सम्पूर्णम्।